आदित्यानामहं विष्णु ज्योतिषां रविरं सुमान मरिचि मर्तामस्मि नक्षत्राणामहं शशि वीराणां सामवेदस्मि देवानामसि वासव इन्द्रियाणां मनश्चास्मि भूतानाम् अस्मिचेतन रुद्राणां शङ्करश्चास्मि वित्ते सजक्षरक्षसां वसनां पापकश्चास्मि मेरुशिखर्यामहम् क्रोधतां च मुखं मां विद्धि पात बृहस्पतिं सेनानीनामहं स्कन्द्यस्तरसामस्मि सागरम् महर्षीनां भृगुरहं गीरामस्मेकमक्षरम् यज्ञानां जपजुगोऽस्मि स्थावराणां हिमालय अस्य सर्ववृक्षाणां देवर्षीणां च नारदां गन्धर्वाणां चित्ररथ सिद्ध्यानां कपिलोमनि उच्चैस्तव समस्याणां विद्धि माम् अमृतोद्भवम् ऐरावतङ्गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधूः प्रजनाश्चास्मि कन्दक्यं सर्पाणामस्मि वासुकी अनन्तस्यास्मि नागाणां गुरून् जादुषामहं पितॄणामज्जमाश्चास्मि जमोषं जसंसं जमतामहं लालश्चास्मि दैत्याणां कालकलयतामहं मृगाणां च मृजन्द्रोऽहं वैनतेयश्च पक्षिणां पवन पवन पोषामस्मि रामशस्त्रभृतामहं जटाणां मकरश्चास्मि श्रोतु श्रुतुषामस्मि जाह्नवी सर्गाणामादिनन्तस्य मध्यं चैवा अमर्जुनम् अध्यात्मविद्या विद्यानां वाद प्रभो दतामहम् अक्षराणाम् अकारोऽस्मि दन्दसमासिकश्च च अहमेवाक्षयो कालधाताहं विश्वतोमुखम् मृत्युसर्वसरश्चाहम् मुद्दवश्च भविष्यताम् कीर्ति श्रीमाक्ष नारीणां स्मृतिमाधिदिच्यमान् बृहस्तामं तथा श्याम्न गायत्री छन्दसामहम् मासानामावशिष्टोऽहं मृदुनां कुसुमाकरम्